अष्टादशः सर्गः रावणागमनम्। तथा विप्रेक्ष्यमाणस्य वनं पुष्पितपादपं विचिन्वतश्च वैदेहीं किञ्चिच्छेषा निशाभवत्। षडङ्गवेदविदुषां क्रतुप्रवरयाजिनां शुश्राव ब्रह्मघोषांश्च विरात्रे ब्रह्मरक्षसाम्। अथ मङ्गलवादित्रैः शब्दैः श्रोत्रमनोहरैः प्राबुध्यत महाबाहुः दशग्रीवो महाबलः। विबुध्यतु यथा कालं राक्षसेन्द्रः प्रतापवान्। स्रस्तमाल्याम्बरधरो वैदेहीमन्वचिन्तयत्। भृशं नियुक्तस्तस्याञ्च मदनेन मदोत्कटः। न स तं राक्षसः कामं शशाकात्मनि गूहितुं। स सर्वाभरणैर्युक्तो बिभ्रच्छ्रियमनुत्तमां तां नगैर्बहुभिर्जुष्टां सर्वपुष्पफलोपगैः वृतां पुष्करिणीभिश्च नानापुष्पोपशोभितां सदा मदैश्च विहगैः विचित्रां परमाद्भुतां ईहां मृगैश्च विविधैः जुष्टां दृष्टिमनोहरैः। वीथि सम्प्रेक्ष्यमाणश्च मणिकाञ्चनतोरणाः नानामृगगणाकीर्णां फलैः प्रपतितैर्वृताम्। अशोकवनिकामेव प्रविशत्सन्ततद्रुमाम् अङ्गनाशतमात्रं तु तं व्रजन्तमनुव्रजत्। महेन्द्रमिव पौलस्त्यं देवगन्धर्वयोषितः दीपिकाः काञ्चनेः काश्चित् जगृहुस्तत्र योषितः। बालव्यजनहस्ताश्च तालवृन्तानि चापराः काञ्चनैरपि भृङ्कारैः जहृः सलिलमग्रतः। मण्डलाग्रान् वृषीन् चैव गृह्यान्या पृष्ठतो ययुः। काचिद्रत्नमयीं स्थालीं पूर्णां पानस्य भामिनी दक्षिणा दक्षिणेनैव तदा जग्राहपाणिना राजहंसप्रतीकाशं छत्रं पूर्णशशिप्रभं सौवर्णदण्डमपरा गृहीत्वा पृष्ठतो ययौ। निद्रामदपरीताक्ष्यो रावणस्योत्तमास्त्रियः अनुजग्मुः पतिं वीरं घनं विद्युल्लता इव। व्याविद्धहारकेयूराः समामृदितवर्णकाः समागलितकेशान्ताः सस्वेदवदनास्तथा घूर्णन्त्यो मदशेषेण निद्रया च शुभाननाः। श्वेदक्लिष्टाङ्गकुसुमाः सुमाल्याकुलमूर्धजाः प्रायन्तं नैरृतपतिं नार्यो मदिरलोचनाः। बहुमानाच्च कामाच्च प्रिया भार्यास्तमन्वयुः स च कामपराधीनः पतिस्तासां महाबलः। सीतासक्तमनामन्दो मदाञ्चितगतिर्बभौ ततः काञ्चीनिनादञ्च नूपुराणाञ्च निस्वनं शुश्राव परमस्त्रीणां स कपिर्मारुतात्मजः। तं चाप्रतिमत्कर्माणम् अचिन्त्य बलपौरुषं द्वारदेशमनुप्राप्तं ददर्श हनुमान् कपिः। दीपिकाभिरनेकाभिः समन्तादवभासितं गन्धतैलावसिक्ताभिः ध्रियमाणाभिरग्रतः। कामदर्पमदैर्युक्तं जिह्मतां रायते क्षणं समक्षमिव कन्दर्पम् अपविद्धशरासनं मथितामृतफेनाभम् अरजो वस्त्रमुत्तमं सलीलमनुकर्षन्तं विमुक्तं सक्तमङ्गदे। तं पत्रविटपेलीनः पत्रपुष्पघनावृतः समीपमुपसङ्क्रान्तं निध्यातुमुपचक्रमे। अवेक्षमाणस्तु तथो ददर्श कपिकुञ्जरः। रूपयौवनसम्पन्ना रावणस्य वरस्त्रियः ताभिः परिवृतो राजा सुरूपाभिर्महायशाः। तन्मृगद्विजसङ्घुष्टं प्रविष्टः प्रमदावनम्। क्षीभो विचित्राभरणः शङ्कुकर्णो महाबलः तेन विश्रवसः पुत्रः सदृष्टो राक्षसाधिपः। वृतः परमनारीभिः ताराभिरिव चन्द्रमाः तं ददर्श महातेजाः
तेजोवन्तं महाकपिः रावणोऽयं महाबाहुः इति सञ्चिन्त्य वानरः सोऽयमेव पुराशेते पुरमध्ये गृहोत्तमे अवप्लुतो महातेजा हनुमान् मारुतात्मजः सतताभ्युग्रतेजः सन् निर्धूतस्तस्य तेजसा पत्रगुह्यान्तरे सक्तो हनुमान् संवृतोऽभवत् सतामसितकेशान्तां शुश्रोणीं संहतस्तनीं दिदृक्षुरसितापाङ्गाम् उपावर्तत रावणः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 18 सर्गः।